आदरणीय समागम सुप्रभातम् सुप्रभातम अत्र वयम समागता है इति तथ्यम अस्माकम राजनैतिक सामाजिकता ने महत्वपूर्ण स्थान धारियंत पुरुष से महात्व प्राण अस्त महार समुदाय जन्म प्राप्य डॉक्टर भीमराव रामजी अंबेडकर बहु भेदभावस्य सामना कृतवान् तदापि सः बम्बे विश्वविद्यालयस्य प्रतिष्ठित एल्फिन्स्टोन् महाविद्यालये प्रवेशं कृतवान् विदेशेषु अर्थशास्त्रे डाक्टरेट् पदवीं प्राप्तवान् प्रथमः भारतीयः आसीत् सः विपन्नजनानाम् अधिकारार्थम् अथकं युद्धं कृतवान् मुख्यतया तस्य प्रयत्नस्य कारणेन एव उत्पीडिताः वर्गाः राजनैतिकक्षेत्रे सहभागिताः वर्धयन् प्रान्तीयसभायाम् आरक्षणं प्राप्तुं समर्थाः अभवन् सः एकः प्रखरः लेखकः आसीत् यः अनेकः पाण्डुलिप्याः लिखितवान् येषु जातिव्यवस्थायाः सङ्घर्षाः प्रभावः च राजनैतिकसमस्याः आर्थिकविषयाः अन्येषां मध्ये प्रकाशिताः आसन् स्वतन्त्रयोत्तरं सः भारतस्य संविधानस्य प्रारूपणसमितेः अध्यक्षः अभवत् सः विभिन्नेषु सर्वकारीयसंस्थासु अनुसूचितजातीनां जनजातीनां च आरक्षणं प्रवर्तयति स्म भारतीयसंविधानस्य पिता स्वतन्त्रभारतस्य प्रथमः वित्तिमन्त्री न्यायमन्त्री च न्याययत्तं कृतः सः मन्यते स्म यत् मनसस्य संवर्धनं मानवस्य अस्तित्वस्य परमं लक्ष्यम् अस्ति तस्य सामाजिकराजनैतिकः आर्थिकसमानतायाः विचारः विकासमार्गे स्थिता असंख्य आत्म आशा ददती धन्यवाद